the main representing all of you, the main office bearers will come here and pray to Bhagavan, and we will be asking him to direct the whole function. So we will be taking him to outside after this. Saya. Om Shri Gurubhyo Namaha. Hari Om. Gananam tva ganapatigam bhavamahe kavim kavinam upamasravastamam jyeshtarajam brahmanam brahmanaspata anasrinvannodibhetseda sadanam prano devi saraswati vachebhar vajini vadhe dheenam vitriyavato ganeshaya namaha saraswatyai namaha Shri Gurubhyo namaha Hari Om ye arvang mudava purane veda vidvamsa vido vadanti adityameva te parivadanti agnim dvitiyam tritiyam cha devata sarva devata prinati ye om namah prachye diseyascha devata etasyam pradivasantyetabhyascha namo namo namah dakshinaye diseyascha devata etasyam pradivasantyetabhyascha namo namah pratyecche diseyascha devata etasyam pradivasantyetabhyascha namo namah uttaraye diseyascha devata etasyam pradivasantyetabhyascha namo namo urdhvaye diseyascha devata etasyam pradivasantyetabhyascha namo namo dharaye diseyascha devata etasyam pradivasantyetabhyascha namo namo vantaraye diseyascha devata etasyam pradivasantyetabhyascha namo namo ganga yamunayor madhye ye vasanti te asmakam chiranjeevitam vardhayant namo ganga yamunayor munibhyascha namo namo ganga yamunayor munibhyascha namo namaha namo mahadvyo namo ardhakebhyo namo yuvadvyo namo asinebhyah yajamadevan yadi shaknuvaamajyayasa chathama vriddhideva namassatase namassatasaspadaye namassaghinam puroganam chakshushe namo dive namo prithivye sapratasabam me gopaya etasatya sada sadaha tamindriyavatakuru sarvamayurupasata devim vajamadanayanta deva tam vishwarupam pashavo vadanti ano mantra urjam duhana dhenuvvagasman apasushtudaito ayam muhurto sumuhurto astu mahanto anugrihnanto sumuhurto astu supratishtidamastu swasti sri akhila bhumandalankara त्रयत्रिंशत् कोटि देवता स्वरूप वेदोद्धरणार्थं धर्मोद्धरणार्थं चित्रावती नदीतीरे अधिसौम्य पुट्टपत्ते क्षेत्रे अवतारकृतानाम् ईश्वराम्बासुत ईप्सितफलप्रदानाम्
सकल ऐक्य स्वरूप सकल मत ऐक्य स्वरूपानां प्रेमाभिवक्षाणां प्रियवचनानां पुट्टपत्ति भुवन चक्रवर्ती श्री सत्यसाईश्वर स्वामिनः चरणारविन्दयोः सप्रश्रियं साञ्जलिं नमस्कुर्मः। अंभस्य पारे भुवनस्य मध्ये नागस्य पृष्ठे महतो महीयान् शुक्रेण द्योदेवं समनुप्रविष्ट प्रजापतिश्चरति गर्भे अन्तः। देवदेवा महादेवा पत्तीशा परमेश्वरा श्री महागणपति भवनार्थम् अनुज्ञां देहि मे प्रभो। देवदेवा महादेवा पत्तीशा परमेश्वरा श्री सत्यसाई पूजा कृतार्थम् अनुज्ञां देहि मे प्रभो। ओम तच्छयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मा ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे चं चतुष्पदे। ओम शांति शांति शांतिः। सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपाद स भूमिं दिशतो वृत्वा अत्यधिष्ठदशाङ्कुलं पुरुषदेवेदं सर्वं यद्भूतं यच्च भव्यम् उदाहृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अतोऽध्यायातश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वोदय पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वं यक्रामत् शासनानशने अभि तस्मात् विराजजायत विराजो अधिपूरुषः सदातो अत्यरिच्यत पश्चात् भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासीदाज्यम् ग्रीष्म इत्म शरद्कविः सप्तास्यासन् परिणयः त्रिसप्तः समिधकृताः देवा यज्ञं धन्वानाः अवध्नन् पुरुषं पशुं तं यज्ञं परिदिशि प्रोक्ष्यन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्मात् यज्ञं बहुलः संवृतं वृषदाज्यं पशुविस्ताविश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्मात् यज्ञात् सर्वभूतः ऋचः सामानि जग्निरे छन्दागुंसि जग्निरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त एके चोभयादतः गावो अजग्निरे तस्मात् तस्मात् जाता अथावयः यत्पुरुषं व्यदधुः कथिता व्यकल्पयन् मुखं किमस्य तो बाहुः काबूरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः
पूर्वतरस्य यद्वैश्यः पद्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद् वायुरजायत नाभ्यामासीदन्तरिक्षं शीर्ष्णौ द्यौ समवर्तत मध्यां भूमिर्निश्रोत्रात् तदा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु भारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन्यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रतिशश्चतस्रः तमेवं विद्वान् अमृतैकमवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि कर्माणि प्रथमान्यासन् देहनाकं महिमानः सजन्ते यत्र पूर्वे साध्या सन्ति देवाः अद्य सम्भूत पृथिव्यैरसाः च विश्वकर्मणः समवर्ततादि तस्य त्वष्टा विगतद्रूपमेति तत्पुरुषस्य विश्वमादानमग्रेः वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् अमृतैः भवति नान्यः पन्था विद्यते यदाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य आदपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्यैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे क्रीश्चते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यातम् इष्टं मनिषाणा अमुं मनिषाणा सर्वं मनिषाणा तच्छयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवीः स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः पूर्वं जिगातु वेषजं शन्नो अस्तु श्रीमतेः शं चतुष्पदे ॐ शान्ति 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 Saira, We are going to start the Ganapati Hosa now. This is one of the very powerful form of worship where we offer the ahutis to Lord Ganesha. Lord Ganesha is Shiva Prasada. So, whatever you pray for, He will grant. Don't have any thought, just concentrate on Him and Concentrate at some of the mantras. you will be all knowing. So concentrate on Him, and some of the mantras you will be knowing. You can also repeat. There is absolutely no harm.
आचम्याम् ॐ केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः केन्द्राय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः उपेन्द्राय नमः हरे नमः श्रीकृष्णाय नमः ओम पवित्रं कृत्वा ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये. By doing which, see 5 times we tap on our forehead. It is proved that the number of neurons by which by tapping on the forehead, the number of neurons it increases and we get better concentration. That is why it is done. This is followed by the pranayama. We will be taking in breath through our left nostril and leaving through right nostril. Our breathing and our mind has got a direct connection. Whenever your mind is disturbed and you want to calm down the mind, the easiest way is take in breath through your left nostril gently and leave it through your right nostril. Do it 3-4 times, when your mind is disturbed, and don't think of anything else. Just concentrate only on the breathing. At that time you will find that your mind just calms down. Because the mind has got a direct connection with the breathing. So we will be doing this once actually, holding your nostril, gently taking breath through your left nostril and leave it through your right nostril. Om Bhu, Om Bhuvaha, Om Suvaha, Om Maha, Om Janaha, Om Tavaha, Om Satyam, Om Tatsavidarvarenyam Bhargo Devasya Dhimahi Dhiyo Yonah Prachodayat. Om Apo Jyotirasho Pradam Brahma Bhurvuvasvarom Bhurvuvasvarom Bhurvuvasvarom. Now the next step is called Sankalpa. That is, literally means Sankalpa means resolve. What is that we are going to do today? And when during the Sankalpa, we will say which place we are doing this. Which place we are doing this, because when Swami said that God will be busy doing the entire, this is not the creation alone. He has got so many people praying for him simultaneously. To catch his attention, we give a proper address. Swami, this is the place we are doing this, and of course in the creation what time we are doing, all these things will be mentioned in Sanskrit. Mamopata samasta duida kshayadvara Sri Parameshwara Prithyartham Adya Brahmanaha Dvitiya Pararthe Shvedavaraha Kalpe Vaivasvada Manvantare Ashtavinshadikame Kaliyuge Prathame Pade Jambudvipe Kraunchadeshe
अस्मिन् प्रदेशे शोभरत्नाम संवत्सरे उत्तरायणे ग्रीष्म ऋतौ वैशाखमासे शुक्लपक्षे अद्य नवम्यां शुभतिथौ वासरः वासरस्तु स्थिरवासरयुक्तायां माघनक्षत्रयुक्तायां शुभयोग शुभकरण एवं गुण विशेषेण विशिष्टायां शुभतिथौ अस्मिन् देशे अस्मिन् राष्ट्रे स्थितानां चातुर्वर्ण्यानां महाजनानां क्षेम स्थैर्य आयु आरोग्य अभिवृद्ध्यर्थं धर्म अर्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थम अचंचल निष्कपट भक्ति वैराग्य सिद्ध्यर्थम. At this moment, all of you close your eyes and think of all your kith and kin and anybody if they are suffering, think of them. Think of your friends, anybody who needs Lord Ganesha's blessings, think all of them silently for few seconds. यावश्चक्ति ध्यान आवाहनेन देवज्ञ प्रकारेण गणपति हवनं करिष्ये. अव उपस्पृश्य ओम स्वस्ति पूर्णाय शिरसे स्वाहा. ओम उत्तिष्ठ पुरुषाय शिखाय वषट्. ओम धूमव्याघ्ने कवचाय हुम्. ओम सप्तजिह्वाय नेत्रत्रयाय वषट्. ओम धनुर्धराय अस्त्राय फट्. ओम सहस्राक्षिषे शिरसे नमः. ओम स्वस्ति पूर्णाय. ओम उत्तिष्ठवृक्षाय शिखाय वषट्. ओम धूमव्याघ्ने कवचाय हुम्. ओम सप्तजिह्वाय वषट्. ओम धनुर्धराय अस्त्राय फट्.
श्वेताय नमः। कृष्णाय नमः। विभूतिये नमः। ओम वैश्वानर लोकिताक्षा सर्वकर्माणि साधया। शहरेन्द्रलो उत्तिष्ठ पुरुषः लोकिताक्षाः साधयने ओम अग्निं प्रज्वलितं वन्दे यादवेदं उदाशनम् पूर्णम् अमलं सम्मिद्धं सम्मिदोमुखम्। सर्वकर्माणि साधयने देहितावे स्वाहा। ओम ह्रीं नमः। ओम ह्रीं नमः। ओम ह्रीं चित्पिंगला हनहना ज्वर ज्वरा दह दह सर्वकर्माणि आज्ञापय स्वाहा। ऐं नमः अस्य होमाग्ने गर्भदानं तर्पयामि नमः। ॐ ऐं नमः अस्य होमाग्ने पुंसवनं तर्पयामि नमः। ॐ ऐं नमः अस्य होमाग्ने सीमन्तोन्नयनं कर्मं कल्पयामि नमः। ॐ ऐं नमः अस्य होमाग्ने गाढकर्मं कल्पयामि नमः। ॐ ऐं नमः
अस्य होमाग्ने गणपतीति नामकरणं कल्पयामि नमः। ॐ ऐं नमः अस्य होमाग्ने अन्नप्राशनकर्मं कल्पयामि नमः। ॐ ऐं नमः अस्य होमाग्ने चौलकर्मं कल्पयामि नमः। ॐ ऐं नमः अस्य होमाग्ने उपनयनोन्नयनं कल्पयामि नमः। ॐ ऐं नमः अस्य होमाग्ने विवाहादिकर्माणि कल्पयामि नमः। That was 16 on that bus. ओम श्रीं क्लीं क्लीं ग्लौं गणपतये वरवरदसर्वधर्मस्वामिने स्वाहा। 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 ओम सद्गुरुदेवाय नमः। ओम अपूर्वाहनाय नमः। ओम वैश्वानराय नमः।
ओम कौमारेन्द्राय नमः। ओम विश्वमुखाय नमः। ओम देव। Now we have the Avahanam of Lord Ganesha here. We will be starting now the actual poem, and one of you can offer this into the. You can offer this into the. This Om Swaha, Om Shrim Swaha, Om Shrim Hrim Swaha, Om Swaha, Om Shrim Hrim Om Swaha, Om Shrim Hrim Swaha, Om Shrim Hrim Hrim Varavaradha Swaha, Om Swaha, Om Shrim Hrim Glaum Ganganapate Varavaradha Swaha Swaha. Om Gananam Tvam Ganapati Havamahe Kavim Kavinamupamashravastamam Jyeshtarajam Brahmanam Brahmanaspada Shrinmannodivisseda Sadhanam Ekadantaya Vidmahe Vakradundaya Dhimahi Tanno Danti Prachodayat. Om Shrim Hrim Klim Glaum Ganganapataye Varavarada Sarvajanam Meva Sumanaya Swaha Swaha. Om Gananam Tvam Ganapatikum Havamahe Kavim Kavinamupamashravastamam Jyeshtarajam Brahmanam Brahmanaspada Shrinmannodivisseda Sadhanam. Om Ekadantaya Vidmahe Vakradundaya Dhimahi Tanno Danti Prachodayat. Om Shrim Hrim Klim Glaum Ganganapataye Varavarada Sarvajanam Meva Samanaya Swaha Swaha. Om Shrim Hrim Klim Glaum Ganganapataye Varavarada Sarvajanam Meva Samanaya Swaha Swaha. Om Gananam Tvam Ganapatikum Havamahe Kavim Kavinamupamashravastamam Jyeshtarajam Brahmanam Brahmanaspada Shrinmannodivisseda Sadhanam Ekadantaya Vidmahe Vakradundaya Dhimahi Tanno Danti Prachodayat. Om Shrim Hrim Klim Glaum Ganganapataye Varavarada Sarvajanam Meva Samanaya Swaha Swaha. Om Gananam Tvam Ganapatikum Havamahe Kavim Kavinamupamashravastamam Jyeshtarajam Brahmanam Brahmanaspada Shrinmannodivisseda Sadhanam Ekadantaya Vidmahe Vakradundaya Dhimahi Tanno Danti Prachodayat. Om Shrim Hrim Klim Glaum Ganganapataye Varavarada Sarvajanam Meva Samanaya Swaha Swaha. Om Gananam Tvam Ganapatikum Havamahe Kavim Kavinamupamashravastamam Jyeshtarajam Brahmanam Brahmanaspada Shrinmannodivisseda Sadhanam Ekadantaya Vidmahe Vakradundaya Dhimahi Tanno Danti Prachodayat. Om Shrim Hrim Klim Glaum Ganganapataye Varavarada Sarvajanam Meva Samanaya Swaha Swaha. Om Gananam Tvam Ganapatikum
उपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत शृण्वन्नोतिभिस्सेदसादनम् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वसमानय स्वाहा। ॐ श्रीं ह्रीं ॐ गणानां त्वां गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत शृण्वन्नोतिभिस्सेदसादनम् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वसमानय स्वाहा। ॐ गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत शृण्वन्नोतिभिस्सेदसादनम् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वसमानय स्वाहा स्वाहा। हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत शृण्वन्नोतिभिस्सेदसादनम् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वसमानय स्वाहा स्वाहा। ॐ गणानां त्वां गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत शृण्वन्नोतिभिस्सेदसादनम् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वसमानय स्वाहा स्वाहा। ॐ गणानां त्वां गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत शृण्वन्नोतिभिस्सेदसादनम् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वसमानय स्वाहा स्वाहा। ॐ गणानां त्वां गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत शृण्वन्नोतिभिस्सेदसादनम् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वसमानय स्वाहा स्वाहा। ॐ गणानां त्वां गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत शृण्वन्नोतिभिस्सेदसादनम् ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वसमानय स्वाहा स्वाहा। ॐ गणानां त्वां गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत शृण्वन्नोतिभिस्सेदसादनम् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वसमानय स्वाहा स्वाहा। ॐ गणानां त्वां गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत शृण्वन्नोतिभिस्सेदसादनम् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वसमानय स्वाहा स्वाहा। ॐ गणानां त्वां गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं
शृण्वन्नोतिभिस्सेदसादनम् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ओम श्रीं क्लीं क्लीं ग्लौं गङ्गणपते वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ओम गणानां त्वां गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिस्सेदसादनम् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ओम श्रीं क्लीं क्लीं ग्लौं गङ्गणपते वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ओम गणानां त्वां गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिस्सेदसादनम् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ओम श्रीं क्लीं क्लीं ग्लौं गङ्गणपते वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ओम गणानां त्वां गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिस्सेदसादनम् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ओम श्रीं क्लीं क्लीं ग्लौं गङ्गणपते वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। ओम गणानां त्वां गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिस्सेदसादनम् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ओम श्रीं ह्रीं क्लीं ग्लौं गङ्गणपते वरवरद सर्वजनं मे वशमानय स्वाहा स्वाहा। गणपते नमः। Now we will be doing the Ahuti with the Ganapati Atharva Shirsham. Om Namaste Ganapataye Tvameva Pratyaksham Tattvamasi Tvameva Kevalam Kartasi Tvameva Kevalam Bhartasi Tvameva Kevalam Hartasi Tvameva Sarvam Khalvidam Brahmasi त्वं साक्षादात्मासि नित्यं स्वाहा। ऋतं वच्मि सत्यं वच्मि स्वाहा। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् स्वाहा। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि स्वाहा। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निरो नभः त्वं चत्वारि वाक्पदानि स्वाहा। त्वं गुणत्रयातीतः त्वं अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं
त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः सुवरों स्वाहा गणादिं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्धेन तुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं ककारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् सभुङ्गिता सन्धिः सैषा गणेश विद्या गणकऋषिः निजगायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः स्वाहा ॐ गं गणपतये नमः स्वाहा ॐ गं गणपतये नमः स्वाहा एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् स्वाहा एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्तै बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितम् नुगम्भिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादो प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वर स्वाहा नमो प्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः स्वाहा ॐ गणपतये नमः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं भर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं स्वाहा ऋतं वच्मि सत्यं वच्मि स्वाहा अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् स्वाहा त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि स्वाहा सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः स्वाहा त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः सुवरों स्वाहा गणादिं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्धेन तुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपम्
ककारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् संहिता सन्धिः सैषा गणेश विद्या गणकऋषिः निधिर्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः ॐ गं गणपतये नमः ॐ गं गणपतये नमः स्वाहा एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् स्वाहा एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादो प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वर स्वाहा नमो भ्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः स्वाहा विघ्नेश्वराय नमः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं स्वाहा ऋतं वच्मि सत्यं वच्मि अवत्वम् ॐ स्वाहा अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोद्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समस्तात् स्वाहा त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि स्वाहा सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं नवस्तात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः सुवरो स्वाहा गणादिं पूर्वमुच्चार्य वर्णादीं सदनन्तरम् अनुस्वारः परतरः अर्धेन्दुरसितं तारेण रुद्धम् एतत्तव मनुस्वरूपम् ककारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् संहिता सन्धिः सैषा गणेश विद्या गणकऋषिः निधिर्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः ॐ गं गणपतये नमः ॐ गं गणपतये नमः स्वाहा एकदन्ताय विद्महे वक्रतुण्डाय
तन्नो दन्ती प्रचोदयात् स्वाहा एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्ते विभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादो प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरस्वाहा नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदर एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः स्वाहा विघ्नेश्वराय नमः। Now, before the Purnahuti is done, this Purnahuti dravyam, it will come to each one of you, one of the volunteer, gents side, somebody's boys, take care of this. Take it to everybody that they will, whatever prayers you have, you pray to Lord Ganesha and you can touch that. Similarly, once you complete the gents side, somebody from the ladies Sevadal, they can take care and make sure that all the ladies are there. Om Bhurannamagne Divye Swaha Om Namvayavendrikhyaya Swaha Swarannamarithyaya Divye Swaha Om Bhuvaswarannam Chandramase Divya Swaha Namo Devebhyaha Bhuvaswarannam Swaha Bhuragne Pradivye Swaha Bhuvayavendrikhyaya Swaha Swarannamarithyaya Divye Swaha Bhuvaswarannam Divya Swaha Namo Devebhyaha Swadha Namo Devebhyas Bhuvaswaragna Om Swaha Bhuragne Pradivye Mate Swaha Bhuvayavendrikhyaya Mate Swaha Suvaradityaya Divye Mate Swaha Bhuvaswarannam Kshatreyya Mate Swaha Namo Devebhyaha Bhuvaswarmaharom Swaha Swaha Swaswaha Swaswaha Om Swaswaha Bhurvavassaha Tatsavidurvarenyam
शान्ति शान्तिः। ॐ पूर्णाहुतिम् उत्तमां जुहोमि सर्वमेवाप्नोति अधो वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति।
Sai Muruga, Sai Muruga, Sai Muruga, Satya Sai Muruga. Sai Muruga, Sai Muruga, Sai Muruga, Satya Sai Muruga. Muruga, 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 Hari Alaga. Muruga, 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 Hari Alaga. Radha, Muruga, Radhi Ramavira, Muruga. Surasamar, Muruga, Subramanya, Muruga. Muruga, Sai Muruga, Sai Muruga, Satya Sai Muruga. Sai Muruga, Sai Muruga, Sai Muruga, Satya Sai Muruga. Sai Muruga, Sai Muruga, Sai Muruga, Satya Sai Muruga. Sai Muruga, Sai Muruga, Sai Muruga, Satya Sai Muruga. ओम जय जगदीश हरे स्वामी सत्य साई हरे भक्त जना संरक्षक भक्त जना संरक्षक पति महेश्वर ओम जय जगदीश हरे शशि वदना श्रीधरा सर्वा प्राणपते स्वामी सर्वा Om
भगवान गणेश महाराज की जय। यदक्षर मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तुते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व साईश्वर। अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मां मत्वा क्षमस्व साईश्वर। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष साईश्वर। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै साईश्वरायेति समर्पयामि। ॐ स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं समस्तलोकाः सुखिनो भवन्तु। काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितः। सज्जनाः सन्तु निर्भयाः अपुत्राः पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः। अगनात् पदनात् सन्तु जीवन्तु शरदः शतम्। ॐ तत्सत् ब्रह्मार्पणमस्तु शब्द ब्रह्मार्पणमस्तु साईश्वरार्पणमस्तु। अनायासेन मरणं विना दैन्येन जीवितं देहि मे कृपया सायं त्वयि भक्तिमचञ्चला। देहान्ते तव सान्निध्यं देहि मे कृपया प्रभो। देहान्ते त्वयि सायुज्यं देहि मे कृपया प्रभो। ॐ तत्सत्। By the supreme grace of Bhagavan, we have successfully completed the Ganapati Homa. Though on the surroundings where it was really so many challenges which we had to face, but still out of His immense mercy and grace, we could